येनाक्षरसमाम्नाय प्रतिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकौरम्बररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं श्रौत्रास्तूयमानो निर्विचेतराम्। इदानीम् उत्तरकृतन्तप्रकरणस्य निवासचितिशरीरोपसमाधानेष्वादेश्च कः इति सूत्रपर्यन्तम् अस्माभिः दृष्टमस्ति। अतः वयम् इदानीम् अग्रे गच्छामः। तत्र अग्रिमं सूत्रमस्ति संख्ये च अनौत्तराधर्ये इति अग्रिमं सूत्रम्। इदं सूत्रमस्ति संख्ये च अनौत्तराधर्ये इति सूत्रमस्ति। तत्र एवमस्ति उत्तरे च अधरे च उत्तराधराः इतरेतर योगद्वन्द्वः। उत्तराधराणां भावः भावार्थे उत्तर औत्तराधर्यम् इति शब्दः। औत्तराधर्यम् इत्युक्ते उत्तराधराणां भावः इति औत्तराधर्यम् इति शब्दः। न औत्तराधर्यम् अनौत्तराधर्यम् यत्र उत्तराधरत्वम् इति अनौत्तराधर्यम् इति अस्ति। तत्र एवमस्ति तत्र तस्मिन् विषये अहं विवरणं करिष्यामि। प्रथमं पदानां विवरणं वयं कुर्मः, तदनन्तरं तस्य विश्लेषणं करिष्यामि। तत्र एतद् एकवारम् अत्र सूत्रं पश्यामः वयं। तत्र अनुवृत्तिः अस्ति। एकक्षणम्। संख्ये पश्यतु त्रिपदं सूत्रं संख्ये च अनौत्तराधर्ये। अत्र पश्यतु अत्र अनुवृत्ति इति किञ्चिदस्ति। अनुवृत्तिविषयः अस्ति। चेः इति अनुवर्तते। पश्यतु हस्तादाने चेः अस्तेये इति सूत्रात् तत्र एतद् अनुवर्तते चेः इति। तदनन्तरं पुनः आदेः इति अनुवर्तते निवासचिति इति सूत्रात्। तदनन्तरं कः इति चः इति अनुवर्तते। एवम् एतत् सर्वम् अनुवर्तते। कः खञ् इत्यादि सर्वेषामपि तत्र यथा पूर्वम् अनुवृत्तिः भवति। पश्यतु एतत् सर्वं च इति अनुवर्तते, कः इति अनुवर्तते। तत् सर्वं तस्मादेव सूत्रात् निवासचिति इति सूत्रात्। खञ् प्रत्ययः पदरुज विशस्पृशो खञ् इति खञ् प्रत्ययः कृदति इति एतावत् तत्र एतस्य अनुवृत्तिः अस्ति। कृदति एतद् भवता स्मर्तव्यम् इति भावः। प्रत्ययः परश्च आद्युदात्तश्च धातोः भावे अकर्तरिचकारके संज्ञायाम् इत्यादि यथा पूर्वम् अत्रापि पुनस्मरणाय उक्तवान्। प्रत्ययः परश्च आद्युदात्तश्च धातोः भावे अकर्तरिचकारके संज्ञायाम् इत्यादि यथा पूर्वं तत्र अधिकाराः भवन्ति। एतावत् कृत्वा तत्र एवमस्ति संख्ये इति अस्ति। संख्ये इति समुदाये इत्यर्थः। संघः नाम प्राणिनां समुदायः संघः। प्राणिनां समुदायः संघः इति तस्य विवरणं। स च द्वाभ्यां प्रकाराभ्यां भवति। संघः द्विधा भवति। एक धर्मसमावेशेन अपरः औत्तराधर्येण इति। संघः इति तत्र एवमस्ति। तत्र एवम् एकमस्ति संघः द्विप्रकारः। प्रथमं तु एवमस्ति धर्मेण। धर्मः इति यदा मानवानां मध्ये एकैक ग्रूप् भवन्ति खलु। तत्र यदा ब्राह्मणानां समुदायः अथवा अन्येषां समुदायः इति भिन्नभिन्नसमुदायाः भवन्ति धर्मानुसारेण।
यदा धर्म तेषां यत्किमपि धर्म इति जाति नास्ति, धर्मः इति तेषां यत्किमपि ते कार्यं कुर्वन्ति, अध्यापकानां समुदायसङ्घः अथवा अन्य किं कवेत् वर्तते न्यायवादिनां सङ्घः, तत् सर्वं धर्मानुसारं भवति। परन्तु उत्तराधर्यम् इत्युक्ते तत्र द्वितीयमस्ति औत्तराधर्यम्, अर्थात् यत्र उपरि अधः उपविशति इति कृत्वा तादृशमपि एक सङ्घः अस्ति। प्रथममस्ति प्रायः मनुष्यसङ्घः इत्यत्र धर्मानुसारमेव भवन्ति, पशुपक्षिणां सङ्घः इति औत्तराधर्येण भवति। यदा पक्षिणः केचन एकवृक्षः तस्य उपरि केचन उपविशन्ति, अधस्तनशाखायाम् अन्ये केचन उपविशन्ति इत्यादि इत्यादि तत्र भवन्ति। तर्हि तत्रापि सङ्घत्वमस्ति, परन्तु तत्र सङ्घता औत्तराधर्यम् इति अस्ति, उत्तर अधः इति तत्र अस्ति। तर्हि आहत्य सङ्घस्य द्विप्रकारकत्वं। प्रथमं तु धर्मानुसारेण सङ्घः, उदाहरणाय तत्र अहम् उक्तवान्, यदा उदाहरणाय अत्र भिक्षुकनिकायः, ब्राह्मणनिकायः, वैयाकरणनिकायः इत्यादि उदाहरणानि अत्र दत्तानि सन्ति। पश्यतु, एतत् सर्वं तत्र एतत् पश्यतु, एतत् सर्वम् एवं तस्य उदाहरणानि सङ्घस्य धर्मानुसारं सङ्घस्य धर्मसमावेशेन सङ्घः भवति इति। एषः सङ्घः तु सामान्यतः मानवेषु दृश्यते, मनुष्यधर्मः भवति एषः। अत्र अनौत्तराधर्यम् इत्यत्र पश्यतु, सूकराणां निचयः। यदा तत्र इदानीम् अस्माकम् अत्र सिद्धान्तकौमुद्यामपि तत्र एकं प्रत्युदाहरणरूपेण सूकरनिचयः इति अस्ति। यदा सूकराणाम् एवं भवति, तत्र सङ्घः भवति। सूकराणां कथं भवति, यदा एका सूकरा अस्ति इति चिन्तयतु, एका सूकरा स्त्री, तस्याः सूकराणां भवन्तः जानन्ति बहूनि अपत्यानि भवन्ति। तर्हि तेषां स्तन्यपानादिसमये केचन शिशवः उपरि तिष्ठन्ति, केचन शिशवः अधः स्थित्वा स्तन्यपानं कुर्वन्ति। तर्हि तत्र उत्तर अनन्तरम् अधर इति भवति। तदेव स्तन्यपानादौ उत्तराधरभावेन शेरते इति तत्र अस्ति। स्तन्यपानादौ उत्तराधररूपेण उत्तराधरभावेन शेरते इति तत्र उत्तराधर्यं भवति। यत्र उत्तराधर्यं न, तत्र किं भवति इति उक्तं, तत्र चेः ककारादेशः खञ्प्रत्ययः अपि भवति। यत्र औत्तराधर्यमस्ति सङ्घे तत्र अयं नियमः नास्ति इत्यर्थः। तत्र इदानीं विषयः पूर्वतनविषयः एव अस्ति, चेः खञ्प्रत्ययः भवति, आद्यचकारस्य तत्र किं भवति इति, आदेः चकारस्य ककारादेशः अपि भवति इति तु पूर्वसूत्रात् वयम् अनुवृत्तिं कृतवन्तः। अत्रापि सूत्रे स एव विषयः किमस्ति, चेः धातोः चिञ्जचयने इति धातोः खञ्प्रत्ययः भवति, अनन्तरं चकारस्य ककारादेशः भवति इत्यर्थः। परन्तु कस्मिन् अर्थे, सङ्घे अनौत्तराधर्ये इति, सङ्घे अनौत्तराधर्ये इति तत्र नियमः। सङ्घार्थः अनन्तरं तत्रापि कीदृशः सङ्घः, औत्तराधर्यसङ्घः न भवति, मनुष्यधर्मः यत्र भवति तत्र इति तस्य सूत्रस्य अर्थः। तदेव चेः खञ् आदेः च कः इति वयं तत्र पश्यामः, सूत्रार्थं पश्यामः। तत्र सङ्घे वाच्ये, तत्र पश्यन्तु भवन्तः, सङ्घे वाच्ये काशिकातः वयं पश्यामः, तत्र किञ्चित् विस्तृतं व्याख्यानमस्ति, विस्तृता टिप्पणी अस्ति। सङ्घे वाच्ये चिनोतेः धातोः खञ्प्रत्ययः भवति, आदेः च कः इति सूत्रार्थः। सङ्घे वाच्ये चिनोतेः धातोः खञ्प्रत्ययः भवति, आदेः च कः इति तत्र एवं सूत्रस्य अर्थः, सूत्रार्थः एवं भवति। अनौत्तराधर्ये इति तत्र विशेषणम्। अनौत्तराधर्ये इति यत्र उत्तराधरत्वं नास्ति तत्र इत्युक्ते तर्हि तत्र अस्माभिः चिन्तनीयं भवति, उत्तराधर्यं कुत्र न भवति। तर्हि तदर्थमेव मया विवरणं दत्तं। सङ्घः द्विविधः, एकः धर्मानुगुणं धर्मसमवेशः, अपरं तु सामान्यम् इति अस्ति। अत्र उत्तराधर्यम् इति अस्ति। औत्तराधर्यम् इति तत्र सामान्यम् अस्ति। तत् सामान्यतः
तत्र एवम् उक्तम् अस्माभिः जन्तूनां प्राणिनां पशुपक्षीणां मध्ये भवति प्राणिविषयत्वादिति सङ्गत्य तत्र न भवति। अस्तु तर्हि अनौत्तराधर्यसङ्ख्ये अर्थे गम्यमाने चिन्यचयनं चयने इति धातोः खन्यप्रत्ययः स्यात् धातोः आदिवर्णस्य चकारस्य स्थाने ककारादेशः च भवति इति सूत्रार्थः। सूत्रार्थः स्पष्टः। किमस्ति? अनौत्तराधर्यसङ्ख्ये वाच्ये अर्थे गम्यमाने ची धातोः खन्यप्रत्ययः भवति। अनन्तरं धातोः आद्यवर्णस्य स्थाने किं भवति? ककारादेशः भवति। एतेषां सर्वेषां शब्दानां प्रयोगं वयं कुर्मः, वयं जानीमः च, परन्तु अत्र नियमः कः इत्येव इदानीम् अस्माभिः अधीतव्यं। किमर्थम् एवं प्रयोगः? निचयः इत्यपि प्रयोगः अस्ति, निकायः इत्यपि प्रयोगः अस्ति, समूहः इत्यर्थे। तर्हि किमर्थं निचयः इति कुत्र प्रयोगः करणीयः, निकायः इति कुत्र प्रयोगः करणीयः इति शास्त्रं पठति चेदेव अवगन्तुं शक्नुवन्ति, अन्यथा अवगन्तुं न शक्नुवन्ति। स एव विषयः अत्र। पश्यतु, सिद्धान्तकौमुद्यां किमस्ति इति वयं पश्यामः। चेः खन्य आदेः च कः इति तत्र एतावदेव उक्तम्। एतस्य पूर्णविवरणं मया इदानीं दत्तम्। एकवारं किमपि तत्र दत्तम् इति पश्यतु। चेः खञ् इति शेषपूरणार्थमिदं चेः खञ् स्यात् सङ्ख्ये वाच्ये न औत्तराधर्ये इत्यर्थः। बालमनोरमायां भवन्तः द्रष्टुं शक्नुवन्ति। बालमनोरमायां चेः खञ् शेषपूरणमिदं तत्र सूत्रे यद् अवशिष्टं तदेव तत्र दत्तं। सूत्रार्थः चेः खञ् स्यात् सङ्ख्ये वाच्ये न औत्तराधर्ये, न तु औत्तराधर्ये इत्यर्थः। उत्तराधरयोः भावः औत्तराधर्यम् इति तदपि मया प्रतिपादितं। प्राणिनां समूहः सङ्घः इति अस्ति। व्याख्यानमेव अत्र शरणम्। इत्युक्ते तत्र सङ्घस्य द्विप्रकारकत्वम् इत्यादिकं वस्तुतः आचार्येण न उक्तमस्ति। अनौत्तराधर्यम् इत्यादिकं कुत्र कथम् इत्यादि विषये आचार्यः किमपि न उक्तवान्। आचार्यः सूत्ररूपेण न औत्तराधर्ये इति उक्तवान्। तर्हि तस्य व्याख्या तु तत्र कथं करणीयम् इति, अथवा एतस्य अर्थः कथं स्वीकरणीयम् इत्यत्र व्याख्यानमेव अत्र शरणं। व्याख्यानेनैव एतत् प्राप्नोति। तदेव व्याख्यानं मया कृतं। सङ्घशब्दस्य द्विप्रकारकत्वम् अनन्तरम् एतत् सर्वं मया प्रतिपादितं। व्याख्यानमेव अत्र शरणम् इति तदुक्तम्। एतावदेव तत्र वक्तव्यमस्ति। तदनन्तरं पुनः एवं तत्र इदानीं सूत्रार्थः स्पष्टः जातः। तदनन्तरं तस्य उदाहरणं वयं पश्यामः। भिक्षुनिकायः इति उदाहरणं। भिक्षुनिकायः भिक्षूणां समूहः, भिक्षुनिकायः प्राणिनां समूहः सङ्घः तदपि मया प्रतिपादितं। भिक्षुनिकायः इति निकायशब्दस्य तु वयम् इतः पूर्वं गतदिवसे निकायशब्दस्य व्युत्पत्तिं कृतवन्तः। नि उपसर्गपूर्वक तत्र चि धातु अनन्तरम् आ इति खन्यप्रत्ययः, तस्य पुनः ककारस्य चकारादेशः भवति। नि की इति भवति। नि की अनन्तरम् अ। भवन्तः गतदिवसे टिप्पणी पुस्तकमस्ति भवतां हस्ते, तर्हि भवन्तः द्रष्टुं शक्नुवन्ति। इदानीम् अहं विशेषतया तस्य लेखनं न करिष्यामि, कारणं तत्पूर्वं भवतां हस्ते अस्ति तस्य नोट्स्। तर्हि वयम् अग्रे गच्छामः। निकायः इति शब्दस्य व्युत्पत्तिः भवति। भिक्षूणां निकायः इति नि की आ वृद्धिः भवति चेत् नि तै आ आय आदेशः निकाय इति भवति। निकाय भिक्षूणां निकायः इति समासः। भिक्षूणां निकायः इति समासे कृते भिक्षुनिकायः इति रूपं भवति। भिक्षुनिकायः इति रूपं। भिक्षुनिकायः। तदनन्तरं पश्यतु, अनौत्तर्याधर्ये इति उक्तम्। अनौत्तर्याधर्ये इति किम् इति तस्य उत्तरम् उक्तं सूकरनिचयः इति। पश्यतु, यत्र तदेव तत्र उक्तं स्तन्यपानादौ उत्तराधरभावेन शेरते इति अस्ति। स्तन्यपानादौ उत्तराधरभावेन शेरते। यदा सूकराणां शिशवः स्तन्यपानकाले
केचन मातुः उत्तरभागे केचन अधः एवं कारणं तादृशी संख्या अस्ति तेन कारणेन तत्रापि संघः अस्ति परन्तु तत्र किमपि एवं नास्ति तत्र सामान्यतः उत्तराधरभावः वर्तते इति तदुक्तं स्तूकरनिचयः इति अनौत्तराधर्ये इति किमर्थम् इति दलप्रयोजनं तत्र उक्तम् अत्र उत्तराधरभावः अस्ति यदा एतस्मिन् काले सूकराणाम् उत्तराधरभावः अस्ति तर्हि उत्तराधरभावः यत्र भवति तत्र तु अयं नियमः नास्ति खञ्जप्रत्ययः न भवति तत्र एरच् इति सूत्रेण अच् प्रत्ययः भवति एरच् इति सूत्रेण अच् प्रत्ययः भवति चय इति भवति गुणः भवति नि चि एरच् इति आ तत्र सार्वधातुक अर्थधातुकयोः इति गुणः भवति नि चे आ अयादेशे निचय इति तत् अस्माभिः पूर्वम् एतदपि पूर्वम् अस्माभिः दृष्टम् संख्ये किम् अर्थात् यत्र संघः भवति प्राणिनां समूहः भवति तत्रैव अयं नियमः अस्ति अन्यत्र न भवति तद् दर्शयितुमेव एकं तत्र अपरम् एकं प्रत्युदाहरणं दत्तं संख्ये किम् इत्यस्य ज्ञानकर्मसमुच्चयः इति तत्रापि समुच्चयः अस्ति पश्यतु सः ज्ञानकर्मसमुच्चयः इति अस्ति ज्ञानकर्मसमुच्चयः इत्यत्र चिञ्जधातुः अस्ति चयः तत्र समुच्चयः इति शब्दः अस्ति समुच्चयः इति शब्दः तत्र ज्ञान अनन्तरं कर्म समुच्चयः अस्ति तत्र किमस्ति ज्ञानकमेव तत्र किमस्ति समुच्चयः इति अस्ति सम उपसर्गपूर्वक तत्र एतत् सर्वं भवति सम उत च इति समुच्चय इति भवति सम उत चि धातुः भवति सम अनन्तरम् उत् उपसर्गः अनन्तरं चि धातुः भवति समुच्चयः इति भवति तत्रापि खञ्जप्रत्ययः न भवति किमर्थं न भवति तत्र संघार्थः नास्ति ज्ञानकर्मसमुच्चयः इत्यत्र ज्ञान अनन्तरं कर्म एतयोः एकत्रित अर्थः अस्ति एकत्रीकरण अर्थः अस्ति ज्ञान कर्म तयोः समवायः समूहः इत्यर्थे परन्तु तत्र किमस्ति समूहः अस्ति परन्तु समुच्चयः अस्ति परन्तु संघार्थः नास्ति किमर्थं संघार्थः नास्ति तत्र प्राणिनां समूहः नास्ति ज्ञानकर्म समुच्चयः इत्यत्र समूहार्थः अस्ति चेदपि संघः इति अर्थः नास्ति किमर्थं नास्ति तत्र एतत् प्रमाणं संघ इत्यस्य अत्र कः अर्थः प्राणिनां समूहः ज्ञानकर्मसमुच्चयः इत्यत्र प्राणिसमूहः नास्ति तस्मात् तत्र अयं नियमः नास्ति इति संख्ये किम् इत्यस्य प्रत्युदाहरणं ज्ञानकर्मसमुच्चयः इति इदं सूत्रं तत्र संघे च अनौत्तराधर्ये इति सूत्रं चेः खञ्य आदेश्च कः भिक्षुनिकायः प्राणिनां समूहः संघः अनौत्तराधर्ये इति किं सूकरनिचयः स्तन्यपानादौ उत्तराधरभावेन शेरते संघे किं ज्ञानकर्मसमुच्चयः इति तत्र सूत्रार्थः विवरणं च एतावदेव एतस्य सूत्रस्य विवरणमस्ति तदनन्तरं वयम् अग्रे गच्छामः अग्रिमं सूत्रमस्ति कर्मव्यतिहारे नच् स्त्रियाम् इति अग्रिमं सूत्रम् कर्मव्यतिहारे इति अस्ति अर्थात् क्रियाविनिमयः कर्मव्यतिहारः इत्युक्ते क्रियाविनिमयः इत्यर्थः एकस्य कार्यम् अपरस्मै ददाति इत्यादि तत्र कर्मव्यतिहारः इति एकस्य कार्यम् अपरः करोति इत्यर्थः यदा अन्यस्य एकस्य योग्यं कार्यम् अन्यः करोति इति कर्मव्यतिहारः वयं जानीमः आत्मनेपथप्रकरणे अस्ति कर्मणि कर्मव्यतिहारे इति तत्र सूत्रमस्ति कर्मव्यतिहारः नाम कर्मणः व्यतिहारः कर्मव्यतिहारः इत्युक्ते परस्परं क्रियाविनिमयः इत्यर्थः कर्मव्यतिहारः इत्युक्ते परस्परं क्रियाविनिमयः इत्यर्थः तस्मिन् इति कर्मव्यतिहारे इति तस्य विग्रहवाक्यं कर्मणः व्यतिहारः कर्मव्यतिहारः
परस्परं क्रियाविनिमयः इत्यर्थः। तस्मिन् तस्मिन् इति सप्तमी एकवचनं कर्मव्यतिहारे इति कर्मणि एकवचनं। तर्हि तत्र एवं तत्र तस्य विग्रहवाक्यं भवति कर्मव्यतिहारे इति। तत्र किं भवति? कर्मव्यतिहारे नच्, कर्मव्यतिहारे सप्तम्यन्तं पदं स्त्रियाम् इति अस्ति। अत्रापि अत्र अत्र एतस्य अनुवृत्तिः न भवति। अकर्तरिचकारके इति अत्र वयं पश्यामः। अकर्तरिकारके इति तत्र न भवति। एकवारम् अत्रापि तस्य सूत्रस्य विवरणं पश्यामः। काशिकायां पश्यामः। पश्यतु, कर्मव्यतिहारे एतत् सर्वम् उक्तं। खञ्यकृत् इति अस्ति। तत्र स्त्रीलिङ्गे भावे नच् प्रत्ययः भवति इति उक्तम्। तत्र पश्यतु, कर्मव्यतिहारे गम्यमाने धातोः नच् प्रत्ययः भवति स्त्रीलिङ्गे वाच्ये तच्च भावे। अत्र उपरि अकर्तरिचकारके इति अनुवृत्तेः अधिकारः दत्तः अस्ति। वस्तुतः अत्र अनुवृत्तिः न भवति। अत्र केवलं भावे अर्थे अयं विषयः भवति। केवलं भावविषये अस्ति अयम्। अकर्तरिचकारके इति तु अत्र न भवति। परन्तु किमस्ति, तत् कापि पेस्ट् वा तादृशदोषः तत्र एतस्यापि अनुवृत्तिः अत्र दृश्यते। परन्तु अस्मिन् सूत्रे तस्य अनुवृत्तिः नास्ति। तस्य अकर्तरिचकारके संज्ञायाम् इत्यस्य अनुवृत्तिः नास्ति। कर्मव्यतिहारः क्रियाविनिमयः परस्परकरणं तस्मिन् विषये धातोः निच् स्यात् स्त्रीत्वे गम्ये इति निच् प्रत्यये विधायकं। निच् नास्ति खलु, नच् अस्ति खलु। एकक्षणं, नच् प्रत्ययः सर्वत्र मुद्रणदोषः अस्ति। अत्र पश्यतु, अत्र निच् इति लिखितमस्ति, उपरि नच् इति लिखितमस्ति। नच् अस्ति, निच् नास्ति। वस्तुतः प्रत्ययः नच् अस्ति, अकारः अवशिष्यते। नकारचकारयोः संज्ञालोपः भवति। तत्र नच् प्रत्ययः विधीयते। तर्हि क्रियाविनिमये अर्थे द्योत्ये, क्रियाविनिमये अर्थे द्योत्ये किं भवति? तत्र धातोः नच् प्रत्ययः भवति। नच् प्रत्ययः भवति इति क्रियाविनिमये द्योत्ये भावे अर्थे नच् प्रत्ययः भवति स्त्रीत्वविवक्षायां। यत्र स्त्रीत्वविवक्षा अस्ति तत्र, सर्वत्र न भवति। यत्र स्त्रीत्वविवक्षा अस्ति तत्र धातोः नच् प्रत्ययः भवति। सूत्रार्थः एवमस्ति। काशिकायामपि एतदेव दत्तमस्ति। तत्र पश्यतु, कर्मव्यतिहारे गम्यमाने धातोः नच् प्रत्ययः भवति स्त्रीलिङ्गे वाच्ये इति तत्र अस्ति। स्त्रीलिङ्गे भावे नच् इति सिद्धान्तकौमुदी। स्त्रीलिङ्गे भावे इत्युक्ते स्त्रीलिङ्गे भावे च वाच्ये धातोः नच् प्रत्ययः भवति इति। अत्र कर्मव्यतिहारे इति तु अस्ति एव। तेन कारणेन सूत्रे अस्ति इति कृत्वा सः तत्र सिद्धान्तकौमुदीकारः कर्मव्यतिहारे इति पदं पुनः न लिखितवान्। तत्र केवलं स्त्रीलिङ्गे भावे नच् इत्येव अस्ति पुस्तके। स्त्रीलिङ्गे भावे नच् इति किमर्थम् उक्तं? तत्र तस्य आशयः एवमस्ति। तत्र कर्मव्यतिहारे इति तु सूत्रे अत्र अस्ति एव, अत्र अस्ति तत्। तेन कारणेन तत्सर्वम् आचार्यः अत्र लिखितवान्। अत्र केवलम् एतद्वयं लिखितवान्, स्त्रीलिङ्गे भावे नच्, कर्मव्यतिहारे इति अस्माभिः स्वीकर्तव्यमस्ति। रैट्? सूत्रस्य उदाहरणं तु तत्र इतोपि सूत्रद्वयमस्ति। तदनन्तरम् एकत्र तत्र तस्य उदाहरणम् एकत्र वदति, एकत्र आगच्छति। परन्तु पश्यतु, अत्र काशिकायां तु व्यावक्रोशी, व्यावहासी इत्यादि उदाहरणानि दत्तानि। एतानि एव उदाहरणानि सिद्धान्तकौमुद्यामपि अस्ति। परन्तु तद्वयम् इतोपि सूत्रद्वयं समाप्य तदनन्तरं वयं पश्यामः। अर्थात् इतोपि सूत्रद्वय उत्तरं मिलित्वा त्रयाणां सूत्राणां तत्र उदाहरणानि दत्तानि सन्ति। तस्मात् इदानीं तस्य द्रष्टव्यम् इति नास्ति। वयं पश्यामः अग्रे। तत्र इदानीम् अग्रिमं सूत्रं पश्यामः। तदनन्तरं पुनरपि इतोपि किमस्ति? कर्मव्यतिहारे नच् स्त्रियाम् इति अस्ति।
नचः स्त्रियाम् अन्य इति अस्ति, न कर्मव्यतिहारे इति अस्ति। त्रीणि सूत्राणि सन्ति। त्रयाणां सूत्राणाम् उत्तरं वयं तस्य किं पश्यामः, उदाहरणं पश्यामः इति अस्ति। रैट्? तर्हि इदं सूत्रं स्पष्टं जातम् इति मन्ये। यत्र कर्मव्यतिहारः यत्र कर्मव्यतिहारे अर्थे गम्यमाने, कर्मव्यतिहारः इत्युक्ते तदपि मया उक्तं, क्रियायाः परस्परविनिमयः इति कर्मव्यतिहारः। तदनन्तरं तत्र स्त्रीत्वे वाच्ये तत्र नच् प्रत्ययः भवति। नच् प्रत्यये तु चकारः इत्संज्ञकः भवति, नकारः अपि इत्संज्ञकः भवति। तस्मात् प्रत्यये तु अनुबन्धलोपोत्तरम् अ इति अवशिष्यते। अ इति तत्र अवशिष्यते। तद् नवीनः प्रत्ययः अत्र आगतः। कारणम् एतावत्पर्यन्तं वयं संज्ञप्रत्ययस्यैव अस्माकं चलति स्म। इदानीं तस्य स्थाने एतद् भवति, तत्र नच् इति प्रत्ययः विधीयते। एतद् भवति। तत्रापि मुद्रणे समस्या आसीत्। नच् इति अस्ति, पश्यतु। नच् इति भवति चेत् नकारस्य अनन्तरं चकारस्य च लोपे तत्र किं भवति, अवशिष्येत अ इति अवशिष्यते। एतद् भवन्तः जानन्तु, अग्रे प्रक्रियासमये एतद् अस्माभिः तत् द्रष्टव्यं भवति। रैट्, अग्रे गच्छामः। नचः स्त्रियाम् अन्य इति अग्रिमं सूत्रं। नचः स्त्रियाम् अन्य इति अग्रिमं सूत्रमस्ति। तत्र नचः स्त्रियाम् अन्य इति त्रिपदं सूत्रं। सर्वशब्दाः स्पष्टाः शब्दाः नचः, नच् प्रत्ययान्त प्रातिपदिकात् इत्यर्थः। नचः इत्युक्ते नच् प्रत्ययान्त प्रातिपदिकात् इति तस्य आशयः। अयं विषयः परिवर्तितः। इदानीं नचः स्त्रियाम् अन्य इति प्रकरणं भिन्नमस्ति, भवन्तः जानन्तु। तत्र प्रकरणमस्ति पञ्चमाध्यायस्य चतुर्थपादे इदं सूत्रम्। पञ्चमाध्यायस्य पश्यतु, सूत्रसङ्ख्यां पश्यतु। पञ्चमाध्यायस्य चतुर्थपादे चतुर्दशतमं सूत्रमिदम्। अर्थात् अस्माकं प्रकरणं कुत्र चलति? अस्माकं प्रकरणं तृतीयाध्यायस्य तृतीयपादे चलति। उत्तरकृदन्तप्रकरणम् इति मुख्यतः कुत्र अस्ति? तृतीयाध्यायस्य तृतीयपादे चलति। परन्तु आनुषङ्गिकं सूत्रम्, इतोपि एकम् आनुषङ्गिकं सूत्रम् अग्रे अस्ति, न कर्मव्यतिहारे इति, तदपि अस्ति। सप्तमाध्यायस्य इतोपि एकं सूत्रमस्ति, एतद् गौणं सूत्रं। पश्यामः। आनुषङ्गिकं सूत्रं नचः इति, अर्थात् सूत्रार्थः नच् प्रत्ययान्तशब्देभ्यः स्त्रीलिङ्गे नित्यम् अन्यप्रत्ययः विधीयते। नच् प्रत्ययान्तशब्देभ्यः स्त्रीलिङ्गे नित्यम् अन्यप्रत्ययः विधीयते इति सूत्रार्थः। सूत्रार्थः स्पष्टः अस्ति, कारणं तत्र नचः इति नच् प्रत्ययान्तशब्देभ्यः स्त्रियाम् इति स्त्रीलिङ्गे वाच्ये अन्य इति नित्यम् अन्यप्रत्ययः विधीयते इति अत्यन्त सरल इति सूत्रमस्ति। तत्र एतेन सह काशिकायां तत्र वदति, तत् पश्यतु। अत्र नच् इति कश्चन कृत् प्रत्ययः, तदिदानीम् अस्माभिः पठितं। काशिकाक्रमः भिन्नः अस्ति खलु, तेन अत्र भिन्नं भवति। कर्तरिक कर्मव्यतिहारे नच् स्त्रियाम् इत्यनेन कर्मव्यतिहारे when exchange of actions is indicated इति वदति। तत्र वदति two people shouting on each other, two people making fun of each other इति तस्मिन् अर्थे व्यावक्रोशः अनन्तरं क्रियाविनिमयः तत्र अस्ति। तत्र व्यावक्रोशः इति, व्यावक्रोशः इत्युक्ते two people shouting on each other, अथवा व्यावहासी इति अस्ति। व्यावहासी इति two people making fun of each other इति तत्र विवरणमपि दत्तमस्ति। तत्र स्त्रीलिङ्गे वाच्ये धातोः नच् प्रत्ययः विधीयते। अस्माद् नच् प्रत्ययात् किं भवति?
अस्मात् नच् प्रत्ययात् वर्तमानसूत्रेण अन्यप्रत्ययः स्वार्थे विधीयते। अत्र अन्यप्रत्ययस्य वैशिष्ट्यं नाम अन्यप्रत्ययः स्वार्थे विधीयते, तस्य विशेष अर्थः कोऽपि नास्ति, स्वार्थे अस्ति तत्र अन्यप्रत्ययः विधीयते स्त्रीलिङ्गे वाच्ये तदपि उक्तं तत्र। तर्हि नच् प्रत्ययान्तशब्देभ्यः स्त्रीलिङ्गे नित्यम् अन्यप्रत्ययः विधीयते स्वार्थे इति अस्ति। तत्र प्रक्रिया अपि अत्र दत्ता अस्ति, वयम् एतं प्रक्रियां वयं पश्यामः, तदनन्तरं सूत्रं दृष्ट्वा तदनन्तरं पुनः एतां प्रक्रियां वयं पश्यामः। मया लेखनीयं नास्ति, अत्रैव प्रक्रिया अस्ति इति कृत्वा किञ्चित् सरलतया अहं वक्तुं शक्नोमि, रैट्। यदा वयम् अग्रिमसूत्रं पश्यामः अनन्तरं पुनः अत्र आगच्छामः। तत्र अग्रिमं सूत्रमस्ति न कर्मव्यतिहारे इति सूत्रमस्ति। न कर्मव्यतिहारे इति अग्रिमं सूत्रम्। अचः तद्धितेषु आदेः वृद्धिः ञिणिति इति अनुवर्तते। एतावत्पर्यन्तम् अनुवृत्तिः अस्ति। तत्र ञित् णित् परे वृद्धिः भवति इति अस्ति खलु, तस्य निषेधः क्रियते कर्मव्यतिहारे। अत्र पश्यतु, कर्मव्यतिहारे यदुक्तं तन्न भवति इत्युक्ते यदा वयं जानीमः ञित् प्रत्ययः परे अस्ति चेत्, णित् प्रत्ययः परे अस्ति चेत् वृद्धिः भवति, अचो ञिणिति इति वृद्धिः भवति, वयं जानीमः अचो ञिणिति इति वृद्धिः भवति। तदेव तत्र उक्तं, यत्र कर्मव्यतिहारः अर्थः भवति तत्र यदुक्तं तन्न भवति इत्युक्ते गुणवृद्ध्यादि न भवति इत्यर्थः। कर्मव्यतिहारे यदुक्तं तन्न भवति। प्रतिषेधागमयोरयं प्रतिषेधः तत्र एवमस्ति। तत्र न कर्मव्यतिहारे इति, कर्मणोः व्यतिहारः कर्मव्यतिहारः इति वयं जानीमः। कर्मव्यतिहारे उक्ते पूर्वसूत्रैः विहित ऐचादि तत्र उक्तमस्ति तत्किमपि न भवति। पूर्वसूत्रेण यद्यद् विधिः अस्ति तत्किमपि न भवति इत्यर्थः। न कर्मव्यतिहारे अस्ति तत्किं कथम् इति अस्माभिः द्रष्टव्यमस्ति उदाहरणेन, तद्वयं पश्यामः। तत्र इदानीम् एतावत्पर्यन्तम् उक्तम्, अर्थात् अत्र ऐच् न स्यात् इति। एकैकत्र एकैकविषयः, अत्र ऐच् विषयः अस्ति, तस्मात् तन्न भवति न कर्मव्यतिहारे। ऐच् इति न याभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इति एकं सूत्रमस्ति, दर्शयामि सूत्रमहम्। प्रक्रियां पश्यामः वयं। व्यावक्रोशी इति अस्ति प्रक्रिया। व्यावक्रोशी इति प्रक्रिया अस्ति, पश्यतु अत्र व्यावक्रोशी इति। अत्र कथं भवति इत्युक्ते वि अव अनन्तरं कृष इति अस्ति। वि उपसर्गपूर्वक, अव उपसर्गपूर्वक, कृष धातु, कृष धातु अस्ति अत्र। कृष धातोः एवमस्ति धातु, कृष धातु अस्ति। कृष आह्वाने रोदने च इति धातु। क्रोशति, आक्रोशः इत्यादि शब्दान् भवन्तः जानन्ति। आक्रोशति, तत्र अयं धातुः कृष आह्वाने रोदने च इति धातुः अस्ति तत्र। कृशात् क्रोशति, क्रोशतः क्रोशन्ति, क्रोशसि क्रोशतः क्रोशथ, क्रोशामि क्रोशावः क्रोशामः इति सिद्धरूपमस्ति। तर्हि अत्र कृषधा, तर्हि वि अनन्तरम् अव अनन्तरं कृष धातोः किं भवति, तत्र वर्तमानसूत्रेण तत्र नच् प्रत्ययः भवति। केन सूत्रेण? कर्मव्यतिहारे नच् स्त्रियाम् इति सूत्रेण नच् प्रत्ययः भवति। तर्हि वि अव कृष नच् इति भवति। अनन्तरं तत्र नचः स्त्रियाम् अन्य इति सूत्रेण अन्य प्रत्ययः भवति। अन्य प्रत्ययः भवति। तर्हि नच् प्रत्ययः अपि भवति, अत्र अन्य प्रत्ययः अपि भवति। नच् प्रत्ययस्य नकारचकारयोः लोपे अ इति अवशिष्यते, अन्य प्रत्ययेपि ञकारस्य लोपे अ इति अवशिष्यते। तर्हि अ वि प्लस् अव, तत्र यणादेशः भवति, तर्हि व्यव
इति भवति। वि अव व्यव वि अव व्यव व्यवक्रोशः इति भवति। व्यवक्रोश व्यवकृश आ तत्र किमस्ति पुनरपि एकवारं पश्यामः वयं। वि अस्ति अनन्तरम् अव अस्ति। अत्र मुद्रणदोषः अस्ति किञ्चित्। अत्रापि किञ्चित् मुद्रणदोषः कश्चन अस्ति। अव इति अस्ति वस्तुतः अव नास्ति अव अस्ति। पूर्णवकारः अस्ति तत्र अव। तदेव व्यवक्रोश इति रूपं भवति। अन्यथा व्यवक्रोश इति न भवति। तत्र वृद्धिनिषेधः कृतः। अहम् अत्रैव दर्शयामि एकक्षणम्। इदानीं पश्यतु अत्र व्यव इति पर्यन्तं वयं दृष्टवन्तः। व्यव इति भवति। अनन्तरं कृश इत्यपि भवति। तदपि वयं दृष्टवन्तः। कृश इति अस्ति। कृश अनन्तरं व्यव कृश इति भवति। तदनन्तरं पुनः आ इति भवति। कृश अनन्तरम् अकारद्वयं तत्र भवति। व्यव कृश आ इति भवति। इदानीं पश्यतु अत्र व्यवक्रोश इति भवति। तत्र एवमस्ति। किं भवति व्यव इति भवति व्यवक्रोश इति भवति। नञ्जत्नमस्ति स्त्रीत्वविवक्षायां नचः स्त्रियाम् अन्यति अन्यप्रत्ययः अपि भवति। तदा पुगन्धलघुपथस्य इति सूत्रेण तत्र गुणः भवति। पुगन्धलघुपथस्य इति सूत्रेण गुणः भवति चेत् तत्र किं भवति व्यवक्रोश इति भवति। व्यवक्रोश इति भवति। कृश पुगन्धलघुपथस्य इति गुणः व्यवक्रोश इति भवति। राइट। अन्तिम इतोपि एक अकारः अस्ति। एकः अकारः तत्र कृश अ कृश क्रोश तर्हि व्यवक्रोश अ इति तिष्ठति। एतावत्पर्यन्तं ज्ञातवन्तः। वि अनन्तरम् अव अनन्तरं कृश अनन्तरं नच अनन्तरम् अन्य। वि अव इको एणचि इति अनादेशः व्यव व्यव कृश अनुबन्धलोपे आ कृश अ कृश अनन्तरं तत्र पुगन्धलघुपथस्य इति सूत्रेण तत्र गुणः भवति चेत् क्रो इति भवति। तर्हि व्यवक्रोश अ इति भवति। एतावत्पर्यन्तम् अस्माभिः दृष्टं। व्यवक्रोश इति भवति चेत् तत्र किं भवितुम् अर्हति। वस्तुतः अयम् अन्यप्रत्ययः तद्धितप्रत्ययः। तत्र अन्यप्रत्ययः तद्धितप्रत्ययः अस्ति इति कृत्वा तत्र किं भवितुम् अर्हति। अत्र तद्धितेषु अचामादेः इति सूत्रेण तत्र आदिवृद्धि भवितुम् अर्हति। व्यवक्रोशः इत्यस्य स्थाने व्यावक्रोश इति भवितुम् अर्हति। परन्तु तत्र कश्चन नियमः। तं सूत्रं बाधित्वा तत्र वयं तद्धितप्रकरणे एकं सूत्रं पठितवन्तः। न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इति एकं सूत्रमस्ति। किमस्ति तत्र किञ्चित् दीर्घं सूत्रमस्ति। अहं दर्शयामि भवतां किञ्चित् ज्ञानाय। तत् सूत्रम् अस्माभिः ये मया सह तद्धितप्रकरणं पठितवन्तः ते जानन्ति। वैयाकरणः इत्यादि रूपाणि ततः निष्पद्यते। न युवाभ्यां एतत् सूत्रं पश्यतु। अत्र न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इति अस्ति। तत्र एवमस्ति। यकारवकाराभ्याम् उत्तरस्य अचामादेः अचः स्थाने वृद्धिः न भवति। ताभ्यां यकारवकाराभ्यां पूर्वम् ऐच आगमौ भवतः इति नीति नीति किति च परे। अतः तत्र किं भवति यकारवकाराभ्याम् उत्तरस्य अचाम् यकारवकाराभ्याम् उत्तरस्य अचां वृद्धिः न भवति। तस्मिन् स्थाने ऐच आगमः भवति इति एक ऐच आगम विधायकं सूत्रमस्ति एतत्। ऐच आगम विधायकं सूत्रमस्ति एतत्। तर्हि तत्र किं भवितुम् अर्हति इत्युक्ते अत्र किं भवितुम् अर्हति। न युवाभ्यां पदान्ताभ्याम् इति
तत्र ऐच् प्रत्ययः भवितुमर्हति तत्र व्या इत्यस्य स्थाने, परन्तु अत्र आचार्यः कथयति ऐच् आगमः न भवति, कारण अत्र वकारः आदौ अस्ति, तर्हि तेन कारणेन तत्र आदिवृद्धिः न भवति, तस्य स्थाने ऐच् भवति इति न युवाभ्यां पदान्ताभ्याम् इति सूत्रस्य अर्थः। तदाधारेण अत्र ऐच् भवितुमर्हति, परन्तु अत्र निषेधः कृतः। कः निषेधः? न कर्मव्यतिहारे इति निषेधः। न कर्मव्यतिहारे इति निषेधः। अत्र किं न भवति? अत्र न कर्मव्यतिहारे इति सूत्रेण ऐच् आगमस्य निषेधः भवति। अत्र ऐच् आगमः न भवति इति तस्य वैशिष्ट्यम्। अर्थात् तत्र न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इति सूत्रेण वृद्धिनिषेधः भवति। वृद्धिनिषेधः भूत्वा ऐच् आगमस्य प्राप्तिः भवति। तस्य ऐच् आगमस्य न कर्मव्यतिहारे इति सूत्रेण तत्र किं भवति? एतद् भवति इति तस्य निषेधः भवति। इत्युक्ते अपवादशास्त्रस्य निषेधः भवति। अपवादशास्त्रस्य निषेधः भवति। अत्र ऐच् न स्यात् इति तदेव आचार्यः अत्र ऐच् न स्यात् इति सूत्रार्थः दत्तः अस्ति। अर्थात् पश्यतु, अत्र सूत्रार्थं पश्यतु, अत्र ऐच् न स्यात् इति अर्थात् कर्मव्यतिहारे अर्थे अपवादशास्त्रं यद् ऐच् अस्ति तत् न भवति इति तदेव उक्तम्। ऐ इति न भवति, तत्र वृद्धिः अस्ति, तद् न भवति। अत्र ऐच् न स्यात् इति कः ऐच् इति भवन्तः इदानीं ज्ञातवन्तः। अर्थात् तद्धितेषु अचामादेः इति आदिवृद्धि उत्सर्गशास्त्रमस्ति, तत् सामान्यं सूत्रं। तस्य स्थाने न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इति सूत्रेण ऐच् प्रत्ययः भवितुमर्हति। अपवादशास्त्रं, तस्य अपवादस्य निषेधः अनेन सूत्रेण क्रियते। अत्र ऐच् न स्यात् इति। यदि अपवादस्य निषेधः क्रियते तर्हि यथा पूर्वं सामान्यसूत्रस्य प्रवृत्तिः भवति, उत्सर्गशास्त्रस्य प्रवृत्तिः भवति। उत्सर्गशास्त्रस्य प्रवृत्तिः भवति चेत् तत्र किं भवति? उत्सर्गशास्त्रं नाम तद्धितेष्वचामादेः। तर्हि तद्धितेष्वचामादेः इति सूत्रेण तत्र आदिवृद्धि। तर्हि किं भवति? व्याव क्रोश अ इति भवति। व्यावक्रोश अ इति भवति। इदानीम् एवं भवति। एतदेव वस्तुतः न कर्मव्यतिहारे इति सूत्रस्य प्रवृत्तिः एवं भवति। पुनरपि एकवारं वदामि, व्यवक्रोश अ इति तिष्ठति, तत्र तद्धितेषु अचामादेः इति नीति किति च, नीति नीति किति परे किं भवितुमर्हति? तत्र किति च इति सूत्रमस्ति, आदिवृद्धिः भवितुमर्हति। इत्युक्ते व्य इत्यस्य स्थाने तत्र आ इति दीर्घः भवितुमर्हति। परन्तु तस्य अपवादनियमः न युवाभ्यां पदान्ताभ्याम् इति सूत्रेण तस्य निषेधः। तत्र ऐच् आगमः भवति। यदा वि कृ वि आ कृ व्याकरण इति भवति खलु, तत्र वैयाकरणः इति भवति खलु, वैयाकरणः इति, तत्र वैयाकरणः इति ऐच् आगमः भवति। एवं वैयाकरणः इति, अन्यथा व्याकरणशब्दात् कथं वैयाकरणः भवति? व्याकरणम् अधीते जानाति, व्याकरणम् अधीते वेत्ति इत्यर्थे वैयाकरणः इति शब्दः। तत्र वैयाकरणः इति शब्दस्य व्युत्पत्तिः एवं भवति, ऐच् आगमः भवति। तर्हि अत्र ऐच् आगमः भवितुमर्हति। ऐच् आगमः भवितुमर्हति चेत् न कर्मव्यतिहारे इति सूत्रेण तस्य निषेधः भवति। तर्हि तस्य निषेधः भूत्वा इत्युक्ते अनेन सूत्रेण निषेधः, तर्हि किं भवति? पुनः निषेधः भवति चेत् तद्धितेषु अचामादेः इति आदिवृद्धिः भवति। आदिवृद्धिः भवति चेत् व्यावक्रोश इति आदिवृद्धिः, व्यावक्रोश अ इति भवति। व्यावक्रोश अ इत्युक्ते तत्र पुनः किं भवति? अन्यप्रत्ययः अस्ति खलु, तद्धितप्रत्ययः अन्यप्रत्ययः। अत्र यस्येति च इति सूत्रेण अकारलोपः भवति। तर्हि व्यावक्रोश भवति।
व्यावक्रोश इति भवति। किमर्थं? तत्र एकस्य अकारस्य लोपः भवति। कस्य? व्यावक्रोश शब्दे यः अकारः अन्तिमः अकारः तस्य लोपः भवति। तस्य लोपः भवति चेत् तत्र किं भवति? तस्य लोपः भवति चेत् तत्र एवं भवति, व्यावक्रोश आ इति भवति। इत्युक्ते व्यावक्रोश आ इत्युक्ते कः अर्थः? तस्य वर्णसमवाये तत्र व्यावक्रोशः इति भवति। व्यावक्रोश इति प्रातिपदिकं भवति। व्यावक्रोश इति प्रातिपदिकं भवति। इदानीं व्यावक्रोशपर्यन्तम् अभवत्। इदानीम् अस्माभिः किं करणीयमस्ति? अन्यप्रत्ययान्तः शब्दः। स्त्रीलिङ्गे वाच्ये इदं कार्यं प्रवर्तते, तद् वयं जानीमः, तद् न विस्मर्तव्यम्। एतत् सर्वं स्त्रीलिङ्गे वाच्ये अस्ति। तस्मात् इदानीं अस्मात् शब्दात् किं भवति? अन्यप्रत्ययान्तः शब्दः अस्ति। अन्यप्रत्ययान्तः शब्दः अस्ति इति कृत्वा तत्र स्त्रीप्रत्ययः भवति। कः स्त्रीप्रत्ययः भवति? नीप् स्त्रीप्रत्ययः भवति। नीप् भवति। टिट्ठाणं द्वयसच् मात्र जग्नस् तयप ठक्क ठञ्य कन्य कुरपः इति सूत्रम्। स्त्रीप्रत्यय प्रकरणं वयं पठितवन्तः। तत्र नीप् प्रत्ययः भवति। नीप् प्रत्ययः भवति अर्थात् व्यावक्रोश शब्दात् नीप् प्रत्ययः। नीप् प्रत्ययः स्त्रीप्रत्ययः टिट्ठाणन् इति सूत्रं तत्र भवन्तः जानन्ति। तत् सूत्रं भवन्तः जानन्ति इति मन्ये। व्यावक्रोश शब्दात् ई इति भवति। व्यावक्रोश शब्दात् ई। व्यावक्रोश शब्दात् ई भवति। व्यावक्रोश शब्दात् ई भवति चेत् तत्र पुनरपि एकवारं यस्येति च इति सूत्रं भवति। पुनरपि यस्येति च इति सूत्रेण तत्रापि किं भवति? व्यावक्रोश शब्दे अन्तिमः अकारः तस्य लोपः भवति। व्यावक्रोश इति भवति। व्यावक्रोश इति अन्तिम अकारस्य लोपः। व्यावक्रोश ई तस्य आशयः कः? व्यावक्रोश ई इत्युक्ते व्यावक्रोशी इति भवति। व्यावक्रोशी इति भवति। तस्मात् तर्हि इदानीं प्रातिपदिकम् अभवत् व्यावक्रोशी इति प्रातिपदिकम्। व्यावक्रोशी इति स्त्रीलिङ्गे प्रातिपदिकं। व्यावक्रोशी इति प्रातिपदिकात् सुप्रत्ययः। सुप्रत्ययस्य लोपः भवति। वयं जानीमः तत्र लोपः भवति। लोपः भवति चेत् व्यावक्रोशी इति शब्दः। एवं तस्य अर्थात् एकस्य उपरि अपरः कोलाहलं करोति, आक्रोशं करोति इति परस्परम् आक्रोशं करोति। तर्हि तत्र व्यावक्रोशी इति तस्य प्रयोगः भवति। व्यावक्रोशी इति शब्दः अर्थात् परस्परम् आक्रोशं करोति इत्यर्थे अयं प्रयोगः भवति। व्यावक्रोशी इति। एवमेव परस्परम् उपहसति तर्हि व्यावहासी इति शब्दः। व्यावहासी इति शब्दः। तत्रापि एवमेवं करणीयं। तत्र एतत् सर्वं यथा पूर्वं तत्र पुनः मया एतत् करणीयम् इति अहं न पश्यामि। भवन्तः तद् द्रष्टुं तत्र एवमेव हस् धातुः भवति तावदेव प्रक्रिया। इदानीं पूर्ण डीटेल् पुनः करणीयं नास्ति। तत्सर्वं यथा पूर्वं करणीयम् अस्ति। एतदस्ति व्यावहासी इति। व्यावहासी इति अत्र दत्तमस्ति। भवन्तः एकवारं द्रष्टुं पश्यन्तु। बि अव हस नच् अन्य व्यावहासी इति समानप्रक्रिया भवति। विवरणस्य आवश्यकता नास्ति। एवमेवं भवति। एवमेवम् अपरमेकम् उदाहरणमपि दत्तमस्ति। व्यावलिखति सा। व्यवहसति सा व्यावहासी। व्यावलिखति सा व्यावलेखी इति अस्ति। व्यावलेखी इति तत्र
एवमस्ति। तावदेव एतस्य विवरणं करणीयमस्ति। इदानीं वयम् अग्रे गन्तुं शक्नुमः। तर्हि अत्र इदानीं कर्मव्यतिहारे इति अस्ति। व्यावक्रोशी अनन्तरं व्यावहासी इति तावत्पर्यन्तम् उक्तं मया। तर्हि तस्य विवरणम् एतेन समाप्तं। तदनन्तरं वयम् अग्रे गच्छामः। अत्र इदानीं प्रकरणम् अनुसरामः। अस्माकं उत्तरकृदन्तप्रकरणस्य उत्तरकृदन्तविधायकं तत्र कृत् प्रत्ययविधायकं सूत्रमस्ति 3344 अभिविधौ भाव इनुन् इति अग्रिमं सूत्रम्। अभिविधौ भाव इनुन् इति तस्य अर्थः इति पदच्छेदः। अभिविधौ इति सप्तम्यन्तं, भाव इति भावे इत्यस्य तत्र सन्धिः अस्ति। भावे इनुन् इति करणीयम्। अभिविधौ भावे इनुन् इति त्रिपदं सूत्रम्। अभिविधौ भावे इनुन् इति तत्र त्रिपदं सूत्रमस्ति। अभिविधौ इति सप्तमी एकवचनं, भावे इति सप्तमी एकवचनं, इनुन् इति प्रत्ययः। इनुन् इति प्रत्ययः भवति। इनुन् इति प्रत्ययः भवति चेत् तत्र अनुबन्धलोपोत्तरम् इन् इति अवशिष्यते। इन् इति अवशिष्यते कारणं तत्र अनुबन्धलोपः भवति खलु। तत्र प्रत्ययः अस्ति इ अनन्तरं नु अनन्तरं न इति प्रत्ययः। इनुन् इति प्रत्ययः भवति। तत्र पश्यतु कथं किम् अवशिष्यते इति। नकारस्य लोपः भवति हलन्त्यम् इति सूत्रेण। तदनन्तरं पुनः नकारोत्तर उकारस्यापि उपदेशे अच् अनुनासिक इत् इति इत्संज्ञालोपः भवति। तर्हि अवशिष्यते इ अनन्तरं न इति अवशिष्यते इति। अत्र अस्मिन् प्रत्यये अनुबन्धलोपोत्तरम् इन् इति अवशिष्येत। इनुन् इति प्रत्ययः नित्यस्ति इति एतस्य वैशिष्ट्यम्। इनुन् इति नित् प्रत्ययान्तः नितन्त प्रत्ययः एषः। अभिविधौ सप्तम्यन्तं तत्र अस्ति। तत्र अकर्तरिकारके इत्यस्य अनुवृत्तिः अत्र न भवति। भावे इत्यस्य अर्थः भवति। तत्र अभिविधि अर्थः भवति। तत्र एवं भवति। एकक्षणम् अत्र पश्यामः वयम्। काशिकामपि पश्यामः। अभिविधौ अभिविधिः अभिव्याप्तिः वयं जानीमः। तत्र अभिविधि इति वयं पूर्वमपि आ इति उपसर्गस्य विषये वयं दृष्टवन्तः। अभिविध्यर्थः अभिविधि इति अभिव्याप्ति तावत्पर्यन्तम् इत्यर्थः। क्रियागुणाभ्यां कार्ष्ण्येन सम्बन्धः इति। तत्र अभिविधि इत्युक्ते क्रियागुणाभ्यां कार्ष्ण्येन सम्बन्धः इति अभिविधि। वयं तत्र आ इति उपसर्गस्य सन्दर्भे वयं पठितवन्तः। आ इत्यस्य एवमेवम् अर्थः अस्ति। तत्र पश्यतु क्रियागुणाभ्यां कार्ष्ण्येन सम्बन्धः इति। अभिविधौ गम्यमाने धातोः भावे इनुन् प्रत्ययः भवति इति अस्ति। अभिविधौ गम्यमाने अर्थात यत्र अभिव्याप्तिरर्थः गम्यः अस्ति तत्र धातोः भावे अर्थे इनुन् इति प्रत्ययः भवति इति सूत्रार्थः। तत्र एवं सूत्रार्थः अस्ति। तर्हि वयं पश्यामः सिद्धान्तकौमुद्यां तु तत्र विशेषार्थः न दत्तः अस्ति। वयं बालमनोरमामपि पश्यामः। अत्र पश्यतु अभिविधौ इति अस्ति। अभिविधौ इत्युक्ते कार्ष्ण्येन सम्बन्धः अभिविधिः। तस्मिन् गम्ये इनुन् स्यात् भावे अर्थे इत्यर्थः इति। बालमनोरमायां तस्य विवरणं दत्तमस्ति। अभिविधौ इत्युक्ते कार्ष्ण्येन सम्बन्धः पूर्णतः सम्बन्धः अभिविधि। तदपि इन्क्लूडेड् इत्यर्थः भवति अभिविधि।
तत्र तस्मिन् गम्ये इत्युक्ते अभिविधौ अर्थे गम्ये इनुन् स्यात् भावे अर्थे इत्यर्थः। आणीनुन् इत्यनेन सूत्रेण इनुणन्दत्तु अन्तात् अण् तद्धितः स्वार्थिकः इत्यर्थः। तत्र अग्रिमसूत्रमस्ति तदेव तत्र आचार्यः उक्तवान्। तत्र सूत्रमपि पश्यामः। विवरणात् पूर्वम् एकम् आनुषङ्गिकसूत्रं तदपि द्रष्टव्यमस्ति। अत्र एतस्य उदाहरणकथनात् पूर्वम् एकम् आनुषङ्गिकं सूत्रं वक्तव्यम्। आणीनूणाः इति तत्र सूत्रम्। आणीनूणाः अण् इनुणः इति पदच्छेदः। आणीनूणाः इति सूत्रम्। आणीनूणः इत्यस्य अण् इनुन् इति पदच्छेदः भवति। उच्चारणं किञ्चित् सम्यक् अस्ति, आनन्ददायक उच्चारणमस्ति आणीनूणः इति। एवम् अस्ति। तर्हि पदच्छेदं पश्यामः। आणीनूणः इत्यस्य अण् अनन्तरम् इनुणः इति अस्ति। प्रथमा एकवचनम् अण् इनुणः इति। इनुन् प्रत्ययान्तशब्दात् स्वार्थे अण् प्रत्ययः भवति इत्यर्थः। एतत् सूत्रस्य अर्थः। तद्धितः प्रत्ययः भवति। तस्य तद्धितसंज्ञा भवति। अण् प्रत्ययस्य तद्धितसंज्ञा भवति। इनुन् इति तत्र अस्ति। कारणं तत्र तद्धित अधिकारे अस्ति इदं सूत्रं। तद्धिताधिकारे अस्ति इति कृत्वा तस्य अण् प्रत्ययस्य इतः पूर्वं यदा वयम् अन्यप्रत्ययं कृतवन्तः तद्वत् तत्र अन्यप्रत्ययस्य तद्धितसंज्ञा आसीत्। तत्रापि अण् प्रत्ययस्य स्वार्थे अण् प्रत्ययः भवति, तस्य तद्धितसंज्ञा भवति इत्यर्थः। यदा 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 तस्य एवं पश्यतु, तत्र उदाहरणं दत्तमस्ति। इदानीं ततः एव वयम् उदाहरणं पश्यामः। एकम् उदाहरणमस्ति सङ्कूटनम् इति एकम् उदाहरणं। सङ्कूटनं सङ्कूटनम् इत्युक्ते कः अर्थः? टु बर्न् फ्रम् आल् सैड्स् इति अस्ति। सर्वतः रवणं, टु शौट् फ्रम् आल् सैड्स् इत्यर्थे कः शब्दः किं भवति? तस्य साम्राविण इति शब्दः भवति। साम्राविण इति शब्दः भवति। सिद्धान्तकौमुद्यां सङ्कुटीनं न एतत् शब्दमस्ति। तत्र पश्यतु, स्वभावतः इनण्यनपत्ये इति स्वभावतः पुल्लिङ्गे अयं शब्दः सारांविणं वर्तते इति तत्र एकः प्रयोगः अपि दत्तः। साम्राविणं वर्तते इति। साम्राविणम् इति शब्दः, साम्राविणशब्दः। सम उपसर्गपूर्वक रू धातु, सम उपसर्गपूर्वक रू धातु अस्ति। अर्थात् रू धातु कस्मिन् अर्थे इति? रौति। पश्यतु, रू शब्दे इति धातु, रू शब्दे इति धातु अदादिगणे अस्ति। रौति, रौति, ऋतः, रुवन्ति इति सिद्धरूपं। तस्य अपरं रूपमपि अस्ति, रवीति, रुवीतः, रुवन्ति इत्यपि रूपमस्ति तत्र एतस्मात् इति। तर्हि वयं प्रक्रियां पश्यामः। प्रक्रियां द्रष्टुं शक्नुमः वयं। साम्रवीण इति अहम् इतः एव दर्शयामि, तर्हि लेखनस्य आवश्यकता किञ्चित् नास्ति इत्यर्थः। पश्यतु, सम उपसर्गपूर्वक रू धातु, अनन्तरम् इनुन् इति प्रत्ययः, तदनन्तरम् अभिविधौ च तत्र अणिनुणः इति सूत्रेण अण् प्रत्ययः इति सर्वं भवति। अण् प्रत्ययः यदा अणिनुणः इति। तर्हि सम रू इनुण अण्। सम अचोञिणिति इति सूत्रेण उकारस्य वृद्धि। सम रौ इनुण अनुबन्धलोपे इ, अण् अनुबन्धलोपे अ इति। सम रौ इन् अ। अवादेशः, आवादेशः भवति चेत् रौ इत्यस्य स्थाने राव इति भवति। सम राव इन् अ इति। सम राविन् अ एचोयवायः। पुनः तद्धितेषु अजामादेः इति आदिवृद्धिः भवति। तर्हि सम इत्यस्य अकारस्य वृद्धि साम राविन् अ, साम्राविन् अ इति भवति। साम्राविन् अ। नस्तद्धिते इति सूत्रेण तत्र टिलोपः भवति। भवितुमर्हति, भवति न, भवितुमर्हति। परन्तु तत्र इनण्यनपत्ये इति सूत्रेण तस्य प्रकृतिभावः भवति। अर्थात् टिलोपः
न भवति, प्रकृतिभावः भवति। इत्युक्ते वस्तुतः राविन् इत्यस्य इन् इति भागस्य लोपः भवितुमर्हति, न स्तत्यते इति। परन्तु किं नास्ति, तत्र निषेधः अस्ति। इनण्यनपत्ये इति सूत्रेण तत्र किं भवति, तं बाधित्वा प्रकृतिभावः भवति। प्रकृतिभावः भवति चेत् साम्राविन् इत्येव तिष्ठति, साम्राविन् इत्येव तिष्ठति, टिलोपः न भवति। तर्हि साम्राविन् आ, साम्राविन, साम्राविन इति भवति। साम्राविन इत्यस्य मूलस्वारः अनुस्वारः भवति साम्राविन इति भवति। नकारस्य अट्कुप्पाङ्गनं व्यवायेपि इति सूत्रेण नत्वं भवति, साम्राविन इति भवति। साम्राविण इति भवति, इति प्रातिपदिकं। साम्राविण इति प्रातिपदिकं। तस्य साम्राविण इति शब्दः तस्मात् स्वातिकार्यं भूत्वा साम्राविणम् इति तत्र नपुंसकलिङ्गे साम्राविणम् इति प्रयोगः भवति। साम्राविणम् इति प्रयोगः भवति। साम्राविणम् इत्यस्य अर्थः तत्र दत्तः अस्ति, यदा सर्वभागेभ्यः चारों ओर से, यदा टू शाउट फ्रॉम ऑल साइड्स इत्यर्थे साम्राविण इति शब्दः। सर्वतः रणत्वं तत् साम्राविणं, दट एक्ट ऑफ येल्लिंग फ्रॉम ऑल साइड्स इति सर्वतः रणवम् इति साम्राविणम् इति अपरं रूपम् इति उदाहरणत्रयम् अस्मिन् काशिकाय ग्रन्थे उदाहरणत्रयमस्ति। सर्वतः संकूटनम्, अनन्तरं सर्वतः रवणम्, अनन्तरं सर्वतः रणवम् इति एव प्रयोगः भवति इति वयम् अत्र तिष्ठामः। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।